यद्विवाले सह सर्वैर्चन्द्रशात्यादेवोऽवसा इष्टुं दातुं समर्थास्युस्तं नाम शिरसा नमः। नमो नमः। अजितोऽहम् अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीरङ्गनाथकीर्तिपरिषदस्य ज्योतिषविभागस्य शास्त्री प्रथमवर्षस्य छात्रोऽस्मि। इदानीम् अहं DSCC 4 इति अन्तर्गत बृहज्जातकग्रन्थस्य सूतिकाध्यायान्तर्गत जातकस्य जन्मसमये पितुः प्रोक्षस्य ज्ञानम् इति विषये किञ्चित् वक्तुम् इच्छामि। अस्मिन् विषये विरज्यवराहमिहिरेण बृहज्जातके उक्तमस्ति श्लोकं पितुर्जातप्रोक्षस्य लग्ननिन्दा पश्यति विदेशस्थस्य च रवे मध्यादृष्टे दिवाकरे इति। पितुर्जातप्रोक्षस्य जातकस्य जन्म भवति तर्हि यदि पिता प्रोक्षे भवति तर्हि कस्मिन् योगे पिता प्रोक्षे भवति। अत्र प्रतिपादितमस्ति लग्ननिन्दां पश्यति। यदि लग्नस्य चन्द्र न पश्यति तर्हि पितुर्जातः प्रोक्षस्य तर्हि जातकस्य जन्मसमये पितुः प्रोक्षे भवति। तथा यदि विदेशस्थस्य च रवे यदि जन्मलग्नस्य चन्द्र न पश्यति तथा च सूर्य दशमस्थानतः चरराशिषु भवेयुः तदा तस्य जातकस्य पितुः विदेशे भवति। तथा यदि लग्नस्य चन्द्र न पश्यति तथा सूर्य दशमभावतः स्थिरराशिषु भवेयुः तर्हि जातकस्य पिता स्वदेशे भवति। तथा च यदि लग्नस्य चन्द्र न पश्यति तर्हि सूर्यतः द्विषभावराशिषु सूर्यदशमभावतः द्विषभावराशिषु भवति तर्हि तस्य जातकस्य पिता मार्गे भवति इति उक्तवान् रामदेवस्य। तथा अथ योगान्तरं प्रोक्षस्य ज्ञानम् इति उक्तवान्। श्लोके उक्तवान् उदयस्थे अपि वा नन्दे कुजे वास्तुं समागते स्थिते वान्तक्षपामात्रे शान्तसुतशुक्रयो उदयस्थे अपि वा नन्दे। यदि शनि लग्ने भवति तथा च चन्द्र लग्नस्य न पश्यति तर्हि अपि तस्य जातकस्य पिता प्रोक्षे भवति। तथा च यदि सप्तम भावगत भौम इत्युक्ते कुजः इत्युक्ते मंगलः सप्तम भावगते भवति तथा चन्द्रमा लग्नं न पश्यति तर्हि अपि पितायाः प्रोक्षस्य ज्ञानम् इति ज्ञातव्यम्। तथा च यदि चन्द्र शुक्रयोः बुधशुक्रयोः मध्ये भवति तथा च चन्द्रमा लग्नं न पश्यति तर्हि अपि तस्य जातकस्य पिता प्रोक्षे भवति इति उक्तवान्